तृतीयसर्गः पद्माणि प्रगृहीतानि सर्वशः प्रियहितं वचः अहोस्मि परमप्रीतः प्रभावश्चातुलो मम यन्मे ज्येष्ठं प्रियं पुत्रं यौवराज्यस्तमिच्छत इति प्रत्यर्चितान् राजा ब्राह्मणानिधमब्रवीत् वसिष्ठं वामदेवं च तेषामेवोपशृण्वतां चैत्रश्रीमाणयमासः मासः पुण्यपुष्पितकाननः राज्याय रामस्य सर्वमेवोपकल्प्यताम् राज्ञस्तु परते वाक्ये जनघोषो महानभूत। शनैस्तस्मिन् प्रशान्ते च जनघोषे जनाधिपः वसिष्ठं मुनिशार्दोलं राजावचनमब्रवीत् अभिषेकाय रामस्य यत्कर्म सपरिच्छदम् तदद्य भगवन् सर्वम् आज्ञापयितुमर्हसि तच्छ्रुत्व भूमिपालस्य वसिष्ठो मुनिसत्तमः आदिदेशग्रतो राज्ञः स्थितान् युक्तान् कृताञ्जलिम् सुवर्णादीनि रत्नानि बलेन् सर्वौषधीरपि शुक्लमाल्याणि लजांश्च पृथक् च मधु सर्पिषी आहतानि च वासांसि रथं सर्वायुधान्यपि चतुरङ्गबलम् चैव गजम् च शुभलक्षणम् चामरव्यजने चोभे ध्वजं छत्रं च पाण्डुरं शतं च शातकुम्भानां कुम्भानामग्निवर्चसां हिरण्यशृङ्गमृषभं समग्रं व्याघ्रचर्म च यच्चान्यत्किञ्चिदेष्टव्यं तत्सर्वमुप कल्प्यताम् उपस्तापयतप्रात अज्ञागारे महीपतेः अन्तःपुरस्य द्वाराणि सर्वस्य नगरस्य च चन्दनस्नश्च्यर्तां चन्दनस्र भिरर्च्यन्ताम् धूपैश्च घ्राणहारिभिः प्रशस्तमन्नं गुणवत् दधिक्षीरोपसेचनम् द्विजानां शतसाहस्रं यत्प्रकाममलं भवेत् सत्कृत्य द्विजमुख्यानां श्वप्रभाते प्रदीयताम् घृतं दधि च लाजाश्च दक्षिणाश्चापि पुष्कलाः सूर्येऽभ्युदितमात्रेष्वो भविता स्वस्तिवाचनम् ब्राह्मणाश्च निमन्त्र्यन्तां कल्प्यन्तामासनानि च आबध्यन्ताम् पताकाश्च राजमार्गश्च सिच्यतां सर्वे च तालापचरा गणिकाश्च स्वलङ्कृताः कक्ष्यान् द्वितीयामासाद्यतिष्ठन्तो नृपवेश्मनः देवायतनचैत्येषु सान्नभक्ष्या स दक्षिणाः उपस्तापयितव्याल्ययोग्या पृथक् पृथक् दीर्घासिबद्धगोधाश्च सन्नद्धामृष्टवासतः महाराजाङ्गनं शोराः प्रविशन्तु महोदयम् एवं व्याधिश्च विप्रौतो एवं व्यादिश्य विप्रौतो क्रियास्तत्र विनिष्ठितौ चक्रतुश्चैव यच्छेषं पार्थिवाय निवेद्य च कृतमित्येव चाब्रूताम् अभिगम्यज्जगत्पतिं यथोक्तवचनं प्रीतौ हर्षयुक् तौ द्विजोत्तमो ततः सुमन्त्रम् द्युतिमान् राजावचनमब्रवीत् रामकृतात्मा भवता शीघ्रमाणीयतामिति सत्ततेति प्रतिज्ञाय सुमन्त्रो राजशासनात् रामम् तत् यात्रायां चक्रे रथेन रथीनांबर अथ त्र सहसीना दशरथ नृपं प्राच्योदीच्या प्रतीच्या भूमिपाः म्लेच्छाश्च चार्याश्च ये चान्ये वनशैलान्तवासिनः उपासाञ्चक्रिरे सर्वे तं देवावासवम् यथा येषामध्ये स राजर्षेर्मरुतामिव वासवः प्रसादस्तो दशरतो ददर्शयान्तमात्मजम् गन्धर्वराजप्रतिमं लोके लोक्यविख्यातपौरुषम् दीर्घबाहुं महासत्वं मत्तमातङ्गगामिनं चन्द्रकान्ताननं रामम् अतीव प्रियदर्शनम् रूपदार्यगुणैपुंसां दृष्टिचित् पहारिणम् धर्माभितप्तापर्जन्यम् ह्लादयन्तमिव प्रजाः नत्ततर्प समायान्तम् पश्यमानो नराधिपः अवतार्य सुमन्त्रस्तु राघवं स्यन्दनोत्तमात् पितुः समीपं गच्छन्तं प्राञ्जलिपृष्ठतोऽन्वगात् स तं कैलासशृङ्गाभं प्रासादं रघुनन्दनः आरुरोहनृपं द्रष्टुं सहसा तेन राघवः स प्राञ्जलिरभिप्रेत्य प्रणतपितोरन्तिके नामस्वं स्वं श्रावयन् रामो वन्दे चरणो पितुः तं दृष्ट्वा प्रणतं पार्श्वे कृताञ्जलिपुटं नृपः गृह्याञ्जलौ समाकृष्य स स्वजे प्रियमात्मजं तस्मै चाभ्युद्यतं सम्यम् मणिकाञ्चनभूषितं दिदेशराजारुचिरं रामाय परमासनं यथासनवरं प्राप्य व्यदीपयत राघवः स्वयैव प्रभयामेरुम् उदये विमलो रविः तेन विभ्राजिता तत्र सा सभापी व्यरोचत विमलग्रहनक्षत्रा शारदे द्यौरीवेन्दुना तम् पश्यमानो नृपते स्तुतोषप्रियमात्मजम् अलङ्कृतमिवात्मानम् आदर्शतलसंस्थितं सतं सुस्थितमाभाष्य पुत्रं पुत्रवताम्बरः उवाचेदं वचो राजा देवेन्द्रमिव कश्यपः ज्येष्ठायामसि मे पत्न्यां सदृश्यां सदृशसुतः पन्नस्त्वं गुणच्येष्टो मम रामात्मजप्रियः त्वया यतप्रजाश्चेमाः स्वगुणैरणोरञ्जिताः तस्मात् त्वं पुष्ययोगेन यौवराज्यमवाप्नुहि कामतस्त्वं प्रकृत्यैव निर्णीतो गुणवाणिति गुणवत्यपितु स्नेहात्पुत्रवक्ष्यामि निहम् भूयो विनयमास्थाय भव नित्यम् जितेन्द्रियः कामक्रोधसमुत्थानि त्यजस्वव्यसनानि च परोक्षया वर्तमानो वृत् प्रत्यक्षया तथा अमात्यप्रभृतिसर्वा प्रजाश्चैवाणोरञ्जय कोष्ठागारायुधागारैः कृत्वा सन्निश्चयान् बहून् इष्टानुरक्तप्रकृतिर्यः पालयति मेदिनीम् तस्य नन्दन्ते मित्राणि लब्ध्वा मृतमिवामराः पुत्रत्वमात्मानं नियमयैवं समाचर तच्छ्रुत्वा सुहृदुस् सुहृदस्तस्य रामस्य प्रियकारिणः त्वरेताशीघ्रमागत्य कौसल्या हैन्यवेदयन् सा हिरन्यं च गाश्चैव रत्नानि विविधानि च व्याधिदेशप्रयाख्येभ्यः कौसल्या प्रमदोत्तमा अथाभिवाद्यराजानं रथमारुह्य राघवः ययो स्वं ज्योति माtweष्मा जनोद्ययै प्रतिपूजितः ते चापि पुराण रूपतेर तदा लाभविवेष्टमोशू नरेन्द्र मामन्त्र्य गत्वा देवांस समानअर्चुरभे प्रघृष्टाह इत्यादि श्री मद रामायने वाल्मीकि आदिक काव्ये अयोध्याकाण्डे तृतीय सर्गः